अथ बुधकवचम्। ॐ अस्य श्री बुधकवचस्तोत्रमहामन्त्रस्य कात्यायन ऋषिः, अनुष्टुप् छन्दः, बुधो देवता, यं बीजं, क्लीं शक्तिः, ॐ कीलकं, मम बुध ग्रह प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः। बां अंगुष्ठाभ्यां नमः, बीं तर्जनीभ्यां नमः, बूं मध्यमाभ्यां नमः, बैं अनामिकाभ्यां नमः, बौं कनिष्ठिकाभ्यां नमः, बहकरतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। बां हृदयाय नमः, बीं शिरसे स्वाहा, बूं शिखायै वषट्, बैं कवचाय हुं, बौं नेत्रत्रयाय वौषट्, बह अस्त्राय फट्, भूर्भुवस्सुवरोमिति दिग्बन्धः। ध्यानम्। बुधं पुस्तकहस्तं च कुङ्कुमस्य समद्युतिं, बुधं ज्ञानमयं सर्वं कुङ्कुमाभं चतुर्भुजं, खड्गशूलगदापाणिं वरमुद्राङ्कितं प्रभुं, पीताम्बरधरं देवं पीतमाल्यानुलेपनं, वज्राद्याभरणोपेतं किरीटमकुटोज्ज्वलं, श्वेताश्वरथमारुह्य मेरुं यान्तं प्रदक्षिणम्। अथ कवचम्। पीताम्बरधरः पातु पीतमाल्यानुलेपनः, बुधः पातु शिरोदेशं, सौम्यः पातु च फालकम्, नेत्रे ज्ञानमयः पातु श्रुतिं पात्विन्दुनन्दनः, घ्राणं गदाधरः पातु भुजौ पुस्तकभूषितः, मध्यं पातु सुराराध्यः पातु नाभिं खगेश्वरः, कटिं कलात्मजः पातु पातु चोरूसुरेश्वरः, जानुनी रोहिणी सूनुः पातु जङ्घे फलप्रदः, पादो बाणासनः पातु पातु सौम्योऽखिलं वपुः। फलश्रुतिः। एतद्धि कवचं पुण्यं सर्वोपद्रवशान्तिदं, सर्वरोगप्रशमनं सर्वदुःखनिवारणं, आयुरारोग्यशुभदं पुत्रपौत्रप्रवर्धनं, यः पठेत् कवचं दिव्यं शृणुयाद्वा समाहितः, सर्वान् कामानवाप्नोति दीर्घमायुश्च विन्दति। इति श्रीस्कान्दे महापुराणे बुधकवचं सम्पूर्णम्।